अमन्दानन्द सन्दोह अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती मृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला आङ्गल्य दास्तु मम मङ्गलदेवतायाः मुग्धा मुहिर्विदधति वदने मुरारे प्रेमत्रपाप्रणहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसन्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणाधम् इन्दीवरोदरसहोदर सहोदरमिन्दिरायाः अमीलिताक्षमधिगम्यमुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनीकपद्मनेत्रं भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः कालान्भुतालि ललितोरसि कैटभारे धाराधरे स्फुरति या कटिदङ्गने वा मातः समस्तजगतां मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितः श्रुतकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि पटाक्षमाला कल्याणमा मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाधिनि मन्मथेन मय्यापते तदिह मन्थरमेक्षणार्थं मन्दालसञ्च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्गसिसौ दुष्कर्म दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनान्भुवाः पृष्ठा विशिष्टमतयोऽपि नरा यया दयार्धा दृष्टास्ति विष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं प्रशिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुड्वज सुन्दरीति सेकम्भरीति शशिशेखरवल्लभे से ष्टिस्थितिप्रलय केलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्नवायै शिक्ते नमोऽस्तु शतपत्रनिकेतनाय पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननाय नमोस्तु दुग्धो दधिजन्मभूम्ये नमोस्तु सोमामृतसोदराय नमोस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापराय नमोस्तु सेङ्गायुधवल्लभाय नमोस्तु देवी भृगुनन्दनाय नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्मी कमलालयायै नमोस्तु दामोदर दामोदरवल्लभायै नमोस्तु कान्ते कमलेक्षणाय नमोस्तु भूत्यै भुवनप्रसूत्ये नमोस्तु देवाधिभिरर्चिताय नमोस्तु नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिसं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसे मुरारी हृदयेश्वरीं भजे सरसिजनयनी सरोजहस्ते धवलतरासुखगन्धमाल्यशोभे भगवती हरिवल्लभे त्रिभुवन त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमसे मृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैरपाङ्गेः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवी मध्य सहस्रपत्रे सुखसन्निविष्टाम् अष्टां पदान् भोरुह पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी ललाटे लिखिता अक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरङ्गिणा ते दुःखदोग्री अम्भोरुहं जन्मगृहं भवत्या वक्षस्थलं भद्रगृहं मुरारिः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिरमाभिरन्वहं त्रयी मयीं त्रिभुवनमातरम् रमा गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि भावितासयाः कनकधारास्तवं यश्चकराचार्यनिर्मितं त्रिसन्धं ह्यः पठे नित्यं सकुबेरा समो भवेत्